కృష్ణపరబ్రహ్మణే నమ అరుణాయనమహం రమణాయ రమణాయనమహం రామకృష్ణాయ నమర్థగు నమ కృష్ణాయ వాసుదేవాయ దేవనాయోమాయ గోవిందాయ నమో నమ మన నారాయణీయంలోని ముప్పై మూడవ దశకం అంబరీషోపాఖ్యానం మొత్తం శ్లోకాలు చెప్తున్నాయి भागनामक नरेन्द्रसुतोम्बरीष सप्तार्णवावृतमयी दयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमना तथैव त्वत्प्रीतये सकलमेव भक्त्येव प्रसादम् येनास्य याचनमृतेऽप्यभिरक्षणाथं चक्रं भवान् प्रविततारकहस्रधारम् व्रतमधो भवदर्शनाथं वर्षं दधो मधुवने यमुनोपकण्ठे पत्या सुमनसा महती वितन्वन् पूजान् द्विजेषु विसृजन् वसुषष्टिकोटिः तत्राधपारणदिने भवदर्चनान्ते दुर्वाससास्यमुनिना भवनं प्रपेदे भोक्तुं मृतश्च सन्नपेण परा मन्दं जगामयमुनां नियमान् ज्ञाधपारणमुहूर्तसमाप्तिखेदात् वा पारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदध दिव्यदृशा क्षिप्यन् क्रुधो धृतजटो वितता न कृत्या कृत्याञ्च तामसि धरां भुवनं दहन्तीम् अग्रे विवीक्ष्यन्नुपत्तिर्नपदार्चकं ते त्वद्भक्तपादमभिवीक्ष सुदर्शनं ते तृत्यानलं सलभयन्वन्वधा धावन्न शेषभुवनेषु भियास पश्यन् निष्वत्र चक्रमपि ते गतवान् विरिञ्चम् कालचक्रमति लङ्घयतीत्यपास्थ सर्वं ययौ स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्यमुनिं न मन्तं रोचे भवान् मृषे न भक्तदासः ज्ञानन्तपः सविनयानि मान्यम् या अम्बरीषपदमेव भजेति भूमन् तावत् समेत्य मुनिना स गृहीतपादो राजापसृज्य भवदस्रमसावदौषी ते चक्रे गते मुनिरधादभिलासि सोस्मै पद्भक्तिमागसि कृतेऽपि राजा प्रतीक्ष मुनिमेकसमामनस्वान् सम्भोज्य साधुतं ऋषिं विसृजन् प्रसन्नम् भुक्त्या स्वयं त्वयि ततोऽपि दृढं रतो भूत् सायुज्यमाप च